नारायणं गुणैः सर्वैरुदीर्णं दोषवर्जितं ज्ञेयं गम्यं गुरुश्चापि नत्वा सूत्रार्थ उच्यते। तथा तो ब्रह्मजिज्ञासा ओं जन्माद्यस्य यतः ओं तत्तु समन्वयात् ओं शास्त्रयोनित्वात् ओं तत्तु समन्वयात् ओं दीक्षतेर्नाशब्दम् ओं इति क्रमेण सूत्राणि उपलब्धानि। तत्र प्रथमसूत्रे ब्रह्मणः जिज्ञासा कर्तव्या इत्युक्तम्। अथातो ब्रह्मजिज्ञासा इति वर्तते। अथ अधिकारप्राप्त्यनन्तरम् अतः मोक्षाख्यप्रयोजनसद्भावात् ब्रह्मजिज्ञासा कर्तव्या। जिज्ञासा नाम ज्ञातुम् इच्छा जिज्ञासा। जिज्ञासायाः अर्थात् यङ्कमपि पुरुषं स्वीकृत्य अस्माभिः इच्छायाः विधानं कर्तुं न शक्यते। भवान् एवम् इच्छां करोतु इति इच्छायाः विधानं कुत्रापि न सङ्गच्छते। यतः रागात् अस्माकम् इच्छा जायते सहजतया। अतः एवम् इच्छां करोतु इति इच्छायाः विधानं कर्तुं न शक्यते। इच्छायाः अविधेयत्वात् इत्युच्यते। अतः अथ अधिकारप्राप्त्यनन्तरम् अतः मोक्षाख्यप्रयोजनसद्भावात् सिद्धे व्युत्पत्तिसद्भावात् इत्यादि बह्वर्थाः निरूपिताः अतः शब्दस्य। अनन्तरं ब्रह्मणः जिज्ञासा जिज्ञासा शब्दस्य विचारे लक्षण इति वर्तते। अतः जिज्ञासा शब्दस्य यद्यपि अयमर्थो वर्तते ज्ञातुम् इच्छा जिज्ञासा इति, परन्तु इच्छायाः विधानं कर्तुं न शक्यते इति दृष्ट्या जिज्ञासा शब्दस्य विचारे लक्षणा क्रियते। एवञ्च मुख्यार्थं विहाय गौणार्थः स्वीक्रियते। तथा गङ्गायां घोषः इत्यत्र गङ्गाशब्दस्य मुख्यार्थो भवति प्रवाहः। प्रवाहस्य प्रवाहे घोषस्य अस्तित्वं न सम्भवति। एवञ्च गङ्गापदार्थस्य प्रवाहस्य घोषपदार्थस्य आधीरपल्लेः अर्थात् ग्रामस्य च परस्परम् अन्वयं कर्तुं न शक्यते, प्रत्यक्षभावो भवति। अतः गङ्गायां घोषः इत्यत्र गङ्गाशब्दस्य यः मुख्यार्थः वर्तते समर्थं विहाय तत्सम्बद्धम् अर्थं लक्षणाव्यापारेण स्वीक्रियते। अतः गङ्गायां घोषः इत्यत्र गङ्गाशब्दस्य प्रवाहः इत्यर्थः। तीरम् इति लाक्षणिको अर्थः। तटः गङ्गातटे घोषः इत्यर्थः सम्पद्यते। तटरूपो अर्थः पुनः लक्षणया बोधितो अर्थः लक्ष्यार्थः इत्युच्यते। एवञ्च शक्तिवृत्त्या बोधितः अर्थः गङ्गाशब्दस्य प्रवाहः, स च वाच्यार्थः, मुख्यार्थः, शक्त्यर्थः, शक्यार्थः इत्युच्यते। तद्विहाय अस्माभिः शक्यसम्बन्धो लक्षणः इति वर्तते। शक्यः कः? प्रवाहः। तस्य प्रवाहस्य सम्बन्धः कुत्र वर्तते? संयोगसम्बन्धः, सामीप्यसम्बन्धः तटे वर्तते। एवञ्च गङ्गा तटे घोषः इति अर्थः अस्माभिः स्वीक्रियते। तटरूपः अर्थः लक्षणया बोधितो अर्थः लक्ष्यार्थः इत्युच्यते। एवञ्च गङ्गा तटे घोषः इति यदि उच्यते तर्हि अन्वयस्य अनुपपत्तिर्न भवति, तात्पर्यस्यापि अनुपपत्तिर्न भवति, शाब्दबोधः अस्माकं जायते। तद्वदिव अत्रापि जिज्ञासायाः विधेयत्वं नास्ति इति उक्तं, सर्वत्र प्रसिद्धं। बाधः भवति जिज्ञासायाः विधाने। अतः साक्षादर्थं विहाय जिज्ञासा शब्दस्य
विचारः इत्यस्मिन् अर्थे लक्षणा क्रियते। एवञ्च विचारः इत्यर्थः लक्ष्यार्थो भवति। अतः ब्रह्मविषयकविचारः कर्तव्यः। कर्तव्यः इति कर्तव्यशब्दस्य पदस्य अध्याहारः भवति। ब्रह्मविषयकविचारः कर्तव्यः इति प्रथमसूत्रस्य अर्थः। एवञ्च ब्रह्मविषयकविचारः क्रियते अस्माभिः। कुतः क्रियते इति चेत् मोक्षः उपलभ्यते। तदेव उक्तं तत्र अतः मोक्षाख्यप्रयोजनसद्भावात् इति उक्तम्। एवञ्च मोक्षाख्यप्रयोजनस्य सद्भावात् तदर्थं सर्वेषां प्रवृत्तिर्भवति। अतः ब्रह्मविषयकविचारः कर्तव्यः। तस्य तादृशमोक्षः कथं वा उपलभ्यते अस्माकम् इति चेत् यदा ब्रह्मविषयकविचारः क्रियते तदैव मोक्षः उपलभ्यते। अतः मोक्षाख्यप्रयोजनसद्भावात् ब्रह्मविषयकविचारः कर्तव्यः इति प्रथमसूत्रार्थः सम्पन्नः। तदनन्तरं तच्छ्रुत्वा अस्माभिः ब्रह्मविषयकविचारं कर्तुं वयं प्रवृत्तिं कुर्मः। परन्तु ब्रह्म इत्यस्य अर्थः एव न ज्ञायते अस्माकं। ब्रह्मशब्दस्य अर्थः विष्णुः इति भवति। तत्र प्रथमसूत्रे निश्चितं सः अर्थः। परन्तु किं तद् ब्रह्म, ब्रह्मणः लक्षणं किम् इति लक्षणमेव न ज्ञायते तर्हि कथं वा तद्विषयकविचारं कर्तुं शक्यते। अतः किं लक्षणकं ब्रह्म इति अस्माकं मध्ये सन्देहः, संशीतिः, विकल्पः जायते। अतः द्वितीयं सूत्रं प्रवृत्तं। ब्रह्मणः लक्षणम् ब्रह्मणः लक्षणमुच्यते द्वितीयसूत्रे। जन्माद्यस्य यतः इति ओम जन्माद्यस्य यतः ओम इति ब्रह्मसूत्रम्। इदानीम् अवतरणिका भाष्यं पठ्यते मया। गोविन्दभाष्यं ननु पूर्व अत्र गोविन्दभाष्यस्य मङ्गलाचरणं किं भवति। गोविन्दभाष्यस्य तत् सत्यं ज्ञानमनन्तं ब्रह्म शिवादिस्तुतं भजद्रूपं गोविन्दं तमचिन्तयं हेतुमदोषं नमस्यामः इति गोविन्दभाष्यस्य मङ्गलाचरणं वर्तते। अस्य मङ्गलाचरणस्य अर्थस्तु ज्ञातो भवति। सत्यं ज्ञानम् अनन्तं ब्रह्म वर्तते। तद्ब्रह्म किं कीदृशं भवति। तद्ब्रह्म शिवादिस्तुतं। शिवादिभिरपि अर्थात् शिवं संश्रिताः सन्ति देवाः इति उच्यते। अतः देवानाम् अधिपो भवति शिवः। तादृशशिवेन स्तुतो भवति इदं ब्रह्म। अर्थात् ब्रह्मशब्दस्य विष्णुः इत्यर्थः। अतः शिवादिस्तुतं ब्रह्म। अनन्तरं कीदृशम् एवं भजद्रूपम् इति लिखितम्। शिवादिदेवताभिः स्तुतो भवति। अपि च भजद्रूपम् भक्तानाम् आराध्यरूपं भवति इदं ब्रह्म इति उच्यते। भजद्रूपम् भजतां भजनं कर्तुं यद्रूपं भवति तद्रूपं भवति ब्रह्म भजद्रूपम्। अनन्तरं तत् किं परब्रह्मम् अर्थात् विष्णुः। गोविन्दं तम् अचिन्तयम्। सः कः ब्रह्म इत्यस्य कः किं चतुर्मुखब्रह्मा वा अथवा जीवो वा इत्यादि प्रश्नान् विधाय अन्ते उक्तं तद्ब्रह्म इत्यस्य विष्णुः गोविन्दः कृष्णः इत्यर्थः। अतः गोविन्दं तम् इति पुनः अत एव उक्तं। तद्ब्रह्म अन्यत् किञ्चिदपि नास्ति। किं
किन्तु गोविन्दः एव साक्षात् श्रीकृष्णः विष्णुः एव ब्रह्मशब्दवाच्यः। एवञ्च अथातो ब्रह्मजिज्ञासा इत्यस्य अर्थः कः? अथ अधिकारप्राप्त्यनन्तरम् अतः मोक्षाख्यप्रयोजनसद्भावात् ब्रह्मजिज्ञासा ब्रह्मणः विचारः कर्तव्यः। ब्रह्मणः विष्णोः श्रीकृष्णस्य गोविन्दस्य विचारः कर्तव्यः इत्येव अर्थः। अतः सः गोविन्दः कीदृशो भवति? भक्तैः आराध्यरूपो भवति। सः भक्तैः आराधयितुं पूजयितुं कीर्तयितुं योग्यो भवति अयं गोविन्दः। अतः भजद्रूपं गोविन्दं तम् अहम् अचिन्तयम् इति उच्यते। अपि च हेतुम् इति उच्यते। हेतुम् इत्यस्य अर्थः कः? हेतुम् इत्यस्य जगत्सृष्ट्यादि कर्ता इत्यर्थः। जगतः हेतुः इदं ब्रह्म, जगतः हेतुः अयं विष्णुः गोविन्दः। अर्थात् सृष्टिस्थित्यादिकं करोति कः? साक्षात् श्रीकृष्णः एव करोति, गोविन्दः एव करोति। अतः हेतुम् इति लिखितम्। अपि च तस्मिन् दोषाः किं सन्ति? नैव। अतः सः अदोषम् इति उक्तम्। दोषातिदूरः भवति। कः? विष्णुः। अतः अदोषम् इत्युक्तम्। एवञ्च अदोषं हेतुं तं गोविन्दं नमस्यामः, नमस्कारं कुर्मः इत्यर्थः। सृष्टिस्थिति लयादीनां कर्ता भवति अयमेव। अदोषं यः कोऽपि विकारादि दोषाः न भवन्ति, जीवगत अज्ञानादिदोषाः न भवन्ति। दोषत्वेन ये परिगणिताः ते यः कोऽपि दोषः भगवति नास्ति, अतः सः अदोषः इति अत्र लिखितम्। मायातीतः वर्तते। तं गोविन्दं वयं नमस्यामः। गोविन्दशब्दस्य बहवः अर्थाः सन्ति, तदपि लिखितं वर्तते। अतः तादृश गोविन्दं वयं नमस्यामः इति मङ्गलाचरणम् आरम्भे गोविन्दभाष्ये तत् विलिखितं वर्तते। एवं कुतो वा विलिख्यते? एतेषां विशेषणानां सार्थक्यं किम् इति चेत्, यद्यपि ब्रह्मसूत्रे ब्रह्मसूत्राणि कति सन्ति? अस्माभिः किमुच्यते? ब्रह्मसूत्राणि तावत् 64,500 ब्रह्मसूत्राणि सन्ति। तेषु तत्र ब्रह्मसूत्रे 4 अध्यायाः सन्ति। प्रथमाध्यायः भवति कः? प्रथमाध्यायः समन्वयाध्यायः इत्युच्यते। अनन्तरम् अविरोधाध्यायः इति उच्यते। साधनाध्यायः इति तृतीयः अध्यायः। फलाध्यायः इति चतुर्थः अध्यायः। अतः तादृश 4 अध्यायेषु यद्यदुच्यते तस्य सर्वस्यापि सङ्ग्रहः अत्र कृतो वर्तते। अतः अत्र सत्यं ज्ञानमनन्तं ब्रह्म शिवादिस्तुतं भजद्रूपं गोविन्दम् इत्यादि शब्दैः तत्र 4 अध्यायेषु ये प्रधानतया यश्च अर्थः प्रतिपादितो वर्तते स तु अर्थः अत्र सूचितो वर्तते। अतः समन्वयः क्रियते। सर्वेषां शब्दानां समन्वयः ब्रह्मणि इति अस्माकं सिद्धान्तः। अतः सर्वशब्दसमन्वयः कुत्र भवति? भगवती एव भवति। तदेव उक्तं गोविन्दं। गाः विन्दतीति गोविन्दः। गाः इत्यस्य अर्थः कः? वचनानि इत्यर्थः। वचनानि इत्यपि अर्थो वर्तते। तैः वेदयितुं शक्यः
अर्थात् वेदवेद्यः भवति अपि च सकलशब्दवाच्यत्वं भगवति वर्तते इति प्रथमाध्यायस्य अर्थः भवति। अनन्तरम् अदोषम् इत्युक्तम्। दोषातिदूरो भवति भगवान् विष्णुः गोविन्दः श्रीकृष्णः। अतः अविरोधाध्यायस्य अर्थः। अनन्तरं पुनः जगज्जन्मादिकारणत्वम् अपि अत्र उक्तम्। अपि च साधनाध्यायः भवति तृतीयोऽध्यायः। भगवतः अपरोक्षज्ञानार्थं साधनं किम् इति तस्मिन् अध्याये सम्यक् निरूप्यते। अत एव भजद्रूपम् इत्यादि शब्दानां प्रयोगः अत्र कृतः। शिवादिस्तुतं स्तोत्रं भवति। तेन ध्यानादिकं यद्यद्वर्तते तत्सर्वम् अपरोक्षज्ञानस्य साधनं भवति इति अत्र सूचितम्। अनन्तरं ज्ञेयं गम्यम् इति वर्तते। अर्थात् अस्माभिः किं सम्पाद्यते ब्रह्मविचारेण इति चेत् मोक्षः सम्पाद्यते। मोक्षार्थम् अस्माकं यत्नः। तदपि अत्र गोविन्दम् इति शब्देन ब्रह्म इति शब्देन अत्र चतुर्थाध्यायस्य अर्थोऽपि विवृतो वर्तते इति चतुर्णाम् अध्यायानां यश्च अर्थः प्रतिपादितः स तु अर्थः अत्रत्य शब्दैः अस्माभिः ज्ञातव्यः। अत एव एतादृशं मङ्गलश्लोकं रचितवन्तः वेदान्ताचार्यः श्रीमद्बलदेव विद्याभूषणः रचितवान् भवति। विद्याभूषणपादाः इति वक्तुं शक्यते। एवञ्च द्वितीयाध्यायस्य आरम्भे द्वितीयसूत्रस्य आरम्भे अवतरणिकाभाष्यम् इति लिखितं वर्तते। तत् भवताम् उपलभ्यते। चतुःपञ्चाशत् पुटे वर्तते। चतुःपञ्चाशत् पुटे अस्माकम् उपलभ्यते जन्मादिकरणम् अवतरणिकाभाष्यम्। ननु सर्वत्र भूमशब्देन च जीवम् अभ्युपेत्य ब्रह्मशब्देनापि तमेव आह प्राक् प्राणप्रक्रियया पतिजायादिप्रीतिसंसूचनया च तस्यैव प्रत्ययत्वात् बृहज्जाति जीवकमलासन शब्दराशिषु इति ब्रह्मशब्दस्य च तत्र रूढेः इत्येतां भ्रान्तिम् अपनेतुम् आरम्भः तैत्तरीयके भृगुर्वै वा वृणिः वर्णं पितरमुपसतार अदीहि भगवो ब्रह्मेति इत्युपक्रम्य पठन्ते। यतो वाचो इमत्तन्ते यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्प्रयन्त्यभिदं विशन्ति तद्ब्रह्म तद्विजिज्ञासस्व इति। यः संशयः जिज्ञास्त्यं ब्रह्म जीवः सर्वेश्वरो वा इति। विज्ञानं ब्रह्म चेद्वेद तस्माच्चेन्न प्रमाद्यति शरीरे पाप्मनो हित्वा सर्वान् कामान् समश्नुते इति। तत्रैव जीवेपि ब्रह्मत्व ध्येयत्वादि श्रवणात् अदृष्टद्वारा भूतोत्पत्त्यादि हेतुत्व संभवाच्च जीव स्यात् इति प्राप्ते जिज्ञास्यस्य ब्रह्मणः लक्षणम् आह ओम जन्माद्यस्य यतः ओम इति। एवञ्च एवं जन्माधिकरणं द्वितीयम् अधिकरणं भवति। तत्र विषयो विषयश्चैव पूर्वपक्षस्ततोत्तरम् अनन्तरं विषयवाक्यं भवति। अधिकरणं नाम किम् इति उक्तं लक्षणम्। अतः तदनुसृत्य विषयो विषयश्चैव पूर्वपक्षस्ततोत्तरम् प्रयोजनञ्च पञ्चैति प्राहुरधिकरणं बुधाः इति वर्तते। अतः अधिकरणं नाम एतत् सर्वं भवितव्यं भवति।
पूर्वं पीठिका इदानीम् आरच्यते अनेन गोविन्द भाष्यकारेण तद् अत्र उक्तम् ननु पूर्वत्र भूमशब्देन च जीवम् अभ्युपेत्य ब्रह्मशब्देनापि तमेव आह पूर्वं प्रथमाधिकरणे अर्थात् पूर्वं नाम प्रथमाधिकरणे भूमशब्दस्य तात्पर्यं किम् भूमशब्दवाच्यः कः इति तत्र भूमशब्दस्य जीवः इत्यर्थः इति विज्ञाय अपि च ब्रह्मजिज्ञासा इत्यस्मिन् सूत्रेऽपि ब्रह्मशब्दः वर्तते ब्रह्मशब्दस्य अर्थः कः ब्रह्मशब्दप्रतिपाद्यः कः इति विचार्य यतः ब्रह्मशब्दस्यापि जीवः इत्येव अर्थः भवेत् इति इदानीं पूर्वपक्षः क्रियते पीठिका यतः भूमशब्दः यो वै भूमा तत्सुखम् इति छान्दोग्योपनिषदि उक्तम् तत्र भूमाशब्दप्रयोगः कृतः यो वै भूमा तत्सुखम् इति उक्तम् तत्र भूमा इति शब्दः वर्तते तत्र प्राणप्रक्रिया तस्य वर्णनं कृतं वर्तते आत्मा वा एषः इत्यपि तत्र लिखितम् अस्ति अतः अपि च एतदपि लिखितं तत्र प्राक् प्राणप्रक्रिया पतिजायादि प्रीतिसंसूचनया च तस्यैव प्रत्ययत्वात् सः कीदृशः पुरुषः जीवः इति ब्रह्मशब्दस्य अर्थः कः जीव इत्येव अर्थः जीव इति कथम् अर्थः इति चेत् ब्रह्मशब्दस्य व्युत्पत्तिरेव एवं वर्तते कथं वर्तते बृहज्जातिजीवकमलासनशब्दराशिषु इति बृहत् ब्रह्म बृहदातोः एते अर्थाः सम्भवन्ति जीवः इति अर्थोऽपि वर्तते शब्दराशिः वेदः इति ब्रह्मशब्दस्य अर्थो वर्तते विष्णुः इत्यपि अर्थो वर्तते बृहत् इत्यपि अर्थो वर्तते कमलासनः चतुर्मुखब्रह्मः इत्यपि अर्थः वर्तते एवं क्रमेण जीवः इति ब्रह्मशब्दस्य जीव इति अर्थः यस्मात् वर्तते भूमाशब्दस्य च जीवम् एव स्वीकृत्य भूमाशब्दप्रयोगः तत्र कृतो वर्तते अतः अत्र प्रथमसूत्रे पुनः अत्र आशङ्का क्रियते अतः अथातो ब्रह्मजिज्ञासा इत्यत्र ब्रह्मशब्दस्य जीवः इत्येव अर्थः स्वीकरणीयः प्राक् प्राणप्रक्रियया पतिजायादिप्रीतिसंसूचनया च तस्यैव प्रत्ययत्वात् इति लिखितम् अर्थात् पूर्वं किमुक्तम् प्राणप्रक्रियायाः वर्णनं कृतं वर्तते अपि च तत्रैव आत्मवाक्यमपि वर्तते आत्मा वा एषः इत्यपि वाक्यं वर्तते अपि च किमुक्तं तत्रैव प्रथमाधिकरणे किमुक्तं यः पतिपुत्रादीनां प्रति प्रीतिं करोति इत्यपि लिखितं वर्तते एवञ्च एतत् सर्वं कुत्र सम्भवति एतत् सर्वं जीवे एव सम्भवति अतः जीवात्मनः ब्रह्मशब्दस्य जीवात्मा इत्येव अर्थः स्वीकरणीयः जीवात्मनः बोधः एव पूर्वं इति ब्रह्मशब्दस्य अपि च तदुच्यते ब्रह्मशब्दस्य अर्थः पुनः जीवात्मा अर्थे रूढिरपि वर्तते ब्रह्मशब्दस्य जीव इत्यर्थे रूढिरपि वर्तते अभिधान इति ग्रन्थे यथा तदपि तत्र धातूनां धात्वर्थोऽपि अत्र प्रतिपादितः बृहज्जातिजीवकमलासनशब्दराशिषु इति एवञ्च ब्रह्मशब्दस्य
अर्थः भवति जीवः इति। बृहत् अर्थात् विश्वव्यापकः इत्यर्थः। निर्वच्छिन्नः परमात्मा इति एकः अर्थः। अनन्तरं जातिरिति वर्तते। ब्रह्मशब्दस्य ब्राह्मणजातिः इत्यर्थः, जीवात्मा इत्यर्थः, चतुर्मुखब्रह्मा इत्यर्थः। एवञ्च ब्रह्मशब्दस्य बहुषु अर्थेषु वेदः इत्यर्थः शब्दराशिषु इति वर्तते। एवञ्च बहुषु अर्थेषु ब्रह्मशब्दस्य रूढिर्वर्तते। अतः ब्रह्मशब्दस्य तात्पर्यं कुत्र वर्तते? अथातो ब्रह्मजिज्ञासा इत्यत्र ब्रह्मशब्दस्य तात्पर्यं वर्तते जीवे। अतः जीवः एव ब्रह्मशब्देन अस्माकं सन्निहितः इति। यदि भ्रान्तिर्भवति, सन्देहो भवति, यदि विकल्पः अस्माकं मनसि आगच्छति, तर्हि तस्याः भ्रान्तेः दूरीकरणार्थम् इदं द्वितीयं सूत्रम् आरब्धम् इत्युच्यते। तदेव मया पठितं। बृहज्जातिजीवकमलासनशब्दराशिषु इति ब्रह्मशब्दस्य तत्र रूढेः, रूढिरपि जीवे रूढिर्वर्तते ब्रह्मशब्दस्य इत्येतां भ्रान्तिम् अपनेतुम् आरम्भः। इयं काचित् भ्रान्तिः वर्तते अन्येषां, तस्याः भ्रान्तेः निवारणार्थम् इदं द्वितीयं सूत्रम् आरब्धम्। अत्र किमुच्यते? जन्माद्यस्य यतः इति। अस्य प्रत्यक्ष प्रवितस्य प्रपञ्चस्य जन्मादि यतः सम्भवति तद् ब्रह्म। ब्रह्म नाम किं? ब्रह्मणः लक्षणं किं? कीदृशं भवति तद् ब्रह्म इति विचार्यमाणे सूत्रे एव भगवान् वेदव्यासः उवाच जन्माद्यस्य यतः। यतः जन्मादि भवति तदेव ब्रह्म इति लिखितम्। अर्थात् जगज्जन्मादिकारणत्वं ब्रह्मणः लक्षणम्। उत्पत्तिस्थितिलयनियमनज्ञानाज्ञानबन्धमोक्षाणां प्रदाता यः वर्तते, तत्कारणं यः भवति तत् ब्रह्म इति ब्रह्मणः लक्षणं लिखितम्। एवञ्च इदानीं ब्रह्म नाम जीवः भवितुमर्हति वा? वेदः भवितुमर्हति वा? चतुर्मुखब्रह्मा भवितुमर्हति वा इति विचारं कर्तुं शक्यते इति दृष्ट्या तदेव तैत्तरीयश्रुतिः एवं वदति। भृगुर्वै वारुणिः वरुणं पितरमुपससार अदीहि मघवो ब्रह्मेति ततपोतप्यत ततपस्तप्त्वा इति तत्र तैत्तरीयश्रुतिर्वर्तते। तैत्तरीय उपनिषदि एवमुक्तम्। भृगुर्वै वारुणिः। वारुणिः कः? भृगुः। अर्थात् वरुणस्य पुत्रः भृगुः। वरुणं पितरम् उपससार। स्वपितरं वरुणं प्रति अयं वारुणिः भृगुः जगाम। अदीहि भगवो ब्रह्म, हे भगवन्, हे पूज्य ब्रह्म, कः ब्रह्म भवितुमर्हति इति मां प्रति अध्यापय, मां प्रति उपदेशं कुरु इति भृगुः स्वपितरं वरुणं प्रति गत्वा एवम् उवाच इति उपक्रम्य तत्र श्रुतिः वदति यतो वा इमानि भूतानि जायन्ते ये न जातानि जीवन्ति यत्प्रयन्त्यभिदं विदन्ति तत् जिज्ञासस्व तद्ब्रह्मेति इति वर्तते। यतो वा इमानि भूतानि जायन्ते, यस्मात् अत्र इमानि भूतानि जायन्ते
अर्थात् पृथिवी अपो तेजो वायुराकाश इति पञ्चभूतानि वर्तन्ते पञ्चभूतानाम् उत्पत्तिः यस्मात् भवति येन जातानि जीवन्ति यस्मादेतानि भूतानि उत्पन्नानि अनन्तरम् एतेषां भूतानां पालनं यः करोति अनन्तरं यत् प्रयन्ति अर्थात् पञ्चभूतानां प्रलयं कः करोति पञ्चभूतेषु मध्ये पञ्चभूतैः एव निर्मितम् इदं शरीरं जीवानां शरीरं जीवस्तु नित्यः जीवस्य आवरकत्वेन यः देहः इदानीं वर्तते यद्देहं वयं पश्यामः तच्छरीरमपि जीवस्य आवरकं यत् शरीरं वर्तते तच्छरीरं पञ्चभूतैरेव निर्मितं वर्तते अतः समस्तचराचर जगतः सृष्टिकर्ता पालनकर्ता संहारकर्ता अपि च अस्मिन् संसारे विद्यमानानां जीवानां यः मोक्षप्रदाता भवति तत् ब्रह्म इति तैत्तिरीय उपनिषदि एतद् उक्तं तत् ब्रह्म तदेव ब्रह्म भवति यस्मात् ब्रह्मणः सकाशादेव उत्पत्तिः स्थितिः लयः नियमनं ज्ञानम् अज्ञानं मोक्षः इत्येतादिकं सर्वं भवति अतः तदेव ब्रह्म तद्विजिज्ञातस्य तस्य विचारः करणीयः कर्तव्यः इति तैत्तरीयोपनिषत् स्पष्टम् उक्तम् अतः द्वितीयाध्यायस्य विषयवाक्यं किम् एतदेव विषयवाक्यम् यतो वा इमानि भूतानि जायन्ते इयं श्रुतिरेव अत्र विषयवाक्यम् इति स्वीक्रियते यः संशयः इदानीं जिज्ञास्यं ब्रह्म जीवः उत सर्वेश्वरः विष्णुः इति विज्ञानं ब्रह्म चेद्वेद तस्मात् चेन्न प्रमाद्यति शरीरे पाप्मनो हित्वा सर्वान् कामान् समश्नुत इति इत्यपि तैत्तरीय उपनिषदि एव उक्तं विज्ञानं ब्रह्म चेद्वेद ब्रह्म जीवः उत परमेश्वरः सर्वेश्वरः कृष्णः वा इति उक्त्वा विज्ञानं ब्रह्म चेद्वेद तत्र उच्यते एतदेव विषयवाक्यं भवति अत्र विषयो विषयश्चैव इति वर्तते विषयः इत्यत्र शङ्करशकारः प्रथमविषयः इत्यत्र षण्मुखशकारः मूर्धन्यशकारः तालव्यशकारः इति उच्यते तत्र संशयः भवति जिज्ञासायाः विषयीभूतं यत् ब्रह्म वर्तते तद्ब्रह्म कः जीवः उत परमेश्वरः पूर्वपक्षवादिभिः वक्तव्यं भवति जीवः जिज्ञास्यः इति तैः उच्यते यतः श्रुतिः वदति विज्ञानं ब्रह्म चेद्वेद इति अर्थात् यदि जीवरूपब्रह्मणः ज्ञानं भवति जीवरूपब्रह्मणः यदि विज्ञानं भवति अर्थात् विवेकपूर्णव्यक्तेः एतज्ज्ञानं यदि भवति तत्र अयं जीवः प्रकृतिभ्यः भिन्नः अपि च अयं जीवः सः बुद्धिमान् अतिभ्रष्टः न एतत् सर्वं विज्ञाय अनन्तरं समस्त एतत् सर्वं विज्ञाय समस्तशारीरकम् अथवा शरीरात् उत्पन्नं यत् पापं वर्तते तत् पापात् मुक्तः सन् अत्यन्तं विशुद्धः भवति अयं जीवः अपि च सर्वान् कामान् अपि
भोगं करोति अतः अस्मिन् वाक्ये जीवः एव ब्रह्मा इति उच्यते अर्थात् ब्रह्मशब्दस्य जीव इत्येव अर्थः इति वदन्ति आत्मावारे श्रोतव्यः मन्तव्यो निदित्यातव्यः इति वर्तते अतः जीवः एव ब्रह्मः भवति स एव ध्येयः भवति इति अस्माकं ज्ञायते अदृष्टविशेषद्वारा समस्तपृथिव्यादि भूतानाम् उत्पत्तिकारणत्वमपि तस्मिन्नेव जीवे वर्तते इत्यपि तत्र उच्यते अतः तादृशस्य जीवस्य ब्रह्म इति शब्देन वाच्यस्य जीवस्य जिज्ञासा करणीया इति उच्यते परन्तु इति पूर्वपक्षः इदानीं पूर्वपक्षः एवं क्रियते तदेव अत्र लिखितम् यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्प्रयन्ते विदं विदन्ति तद्ब्रह्म तद्विजिज्ञासास्व इत्युक्तम् जिज्ञास्यं ब्रह्म जीवः सर्वेश्वरो वा इति विचार्य विज्ञानं ब्रह्म चेद्वेद तस्मात् चेन्न प्रमाद्यते शरीरे पाप्मनो हित्वा सर्वान् कामान् समश्नुते इति तैत्तरीयश्रुतिर्वदति इति तत्रैव जीवेपि ब्रह्मत्व ज्ञेयत्वादिश्रवणात् ब्रह्मत्वं जीवे उक्तम् ध्येयत्वं ध्यानयोग्यत्वं जीवे उक्तम् एवञ्च ब्रह्मत्वज्ञेयत्वादिश्रवणात् अदृष्टद्वारा एवञ्च जीवे यददृष्टं वर्तते तेन अदृष्टेन भूतादीनाम् उत्पत्तिरपि भवति इति भूतोत्पत्त्यादिहेतुत्वसम्भवाच्च अत्र ब्रह्मशब्देन वाच्यः जीवः स्यात् इति पूर्वपक्षः समुत्पन्नः तस्य उत्तरं वक्तुं द्वितीयं सूत्रम् आरब्धं वर्तते जन्माद्यस्य यथा इति एतावत्पर्यन्तं तत्र जन्मादिकरणस्य अवतरणिकाभाष्यम् इति वर्तते अवतरणिकाभाष्ये एतत् सर्वं लिखितम् हरये नमः।